नमस्ते प्रिय प्रेक्षकाः। अत्राहं श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः नवमः श्लोकः पठामि। एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तपः न योत्स्य इति गोविन्दमुक्त्वा तूष्णीं बभूवः। अथ श्लोकस्य अस्य पदच्छेदः। एवम् उक्त्वा हृषीकेशं गुडाकेशः परन्तपः न योत्स्ये गोविन्दम् इति उक्त्वा तूष्णीं बभूव। अथ श्लोकस्य अस्य अन्वयः। सञ्जयः उवाच परन्तपः गुडाकेशः हृषीकेशम् एवम् उक्त्वा पुनः अपि न योत्स्य इति गोविन्दं प्रति उक्त्वा तूष्णीं बभूव। अथ श्लोकस्य अस्य सारांशः। सञ्जयः राजानं धृतराष्ट्रं प्रति इत्थं ब्रवीति। अनन्तरम् अरिविमर्दनः अर्जुनः भगवन्तं कृष्णं प्रति इत्थमुक्त्वा अहं युद्धं न करिष्यामि इति निश्चित्य स मौनं तत्र उपविष्टः अस्ति। धन्यवादः।